हरि ओम् ॐ श्रीगुरुभ्यों नमः ॐ नमो भगवते वासुदेवाय श्रीमद्भागवतं तृतीयस्कन्ध अथ षष्ठोऽध्याय ब्रह्मो वाजा वाजार्मुखं क्षेत्रं छन्दसां सप्तधा तव हव्यकव्यामृतानानां जिह्वा सर्वरसस्य च सर्वासूनां च वायोश्च तन्नाशे परमायणे अश्विनो रोषधीनां च प्राणो मोदप्रमोदयो रूपाणां तेजसां चक्षुर्दिव सूर्यस्य साक्षिणी कर्णौ दिशां च तीर्थानां श्रोत्रमाकाशशब्दयो तद्गात्रं वस्तुसाराणां सौभगस्य च भाजनं त्वगस्य स्पर्शवायोश्च सर्वमेतस्य चैवहीं रोमाण्युद्विजजातीनां यैर्वा यज्ञस्तु सम्भृत केशश्मश्रुनखान्यस्य ब्रविद्युदाम् बाघवो लोकपालानां प्रायश क्षेमकर्मणां विक्रमो भुर्भुव स्वश्च क्षेमस्य शरणस्य च सर्वकामवरस्यापि हरिश्चरण आस्पदम् अफं वीर्यस्य सर्गस्य पर्जन्यस्य प्रजापदे पुंसशिष्ण उभस्तस्तु प्रजात्यानन्दनिर्वृते पयो पायुर्यमस्य मित्रस्य परिमोक्षस्य नारद हिंसाय निर्धेर्मृत्युर्निरयस्य गुद स्मृद पराभूरधर्मस्य पश्चिम नाड्यो नदनदीनां तु गोत्राणामस्ति संहृदि अव्यक्तरससिन्धूनां भूतानां नितनस्य च उदरं विदितं पुंसो हृदयं मनसः पदं धर्मस्य मम तुभ्यं च कुमाराणां भवस्य च विज्ञानस्य च सत्त्वस्य परस्यात्मा परायणम् अहं भवान् भवश्चैव त इमे मुनयोग्रजा सुरा सुरनरा नाघा खा, खा मृगसरिसृ गन्धर्वाप्सरसो यक्ष यक्षो भूतगणोरगा पशवः सिद्धा विद्या ध्राश्चरणाद्रुमा अन्ये च विविधा जीवा जलस्तल न भौकसा ग्रहर् सर्वं पुरुष एवेधं भूधं भवच्छयत् तेनेदमावृतं विश्वं विदष्टिमधितिष्ठधि स्वदिष्ण्यं प्रदभन् प्राणो बहिश्च प्रदपत्यसौ एवं विराजं प्रदभं स्तबत्यन्तर्बहिः पुमान् सौ मृदस्य भयस्येषो मर्त्यमन्नं यदत्यगात् महिमैष तदो ब्रह्मन् पुरुषस्य दुरत्यय पादेषु सर्वभूतानि पुंस स्त्रितिपदो विदु अमृतं क्षेममभयं त्रिमूर्धनो धायि पादास्त्रयो बहिश्चासन् अप्रजानां य आश्रमा अन्धस्त्रिलोक्यस्तबरो गृहमेथो बृहत् प्रद विचक्रमे विश्वं शासनानशने उभे

तेषु यज्ञस्य पशव सवनस्पदय कुशा इदं च देवयजनं कालश्चोरुगुणानुद वस्तून्योषधय स्नेहा रसलोहमृदो जलं त्रिजो सामान्य च च सत्तमा नामधेयानि मन्त्राश्च दक्षिणाश्च व्रतानि च देवतानुक्रम कल्प सङ्कल्पस्तन्त्रमेव च गदयो मदय श्रद्धा प्रायश्चित्तं समर्पणं पुरुषावयवैरेदे संहारा संवृता मया इति संवृतसंहार पुरुषावयवैरहं तमेव पुरुषं यज्ञं तेनैवाय जमीश्वरम् तदस्ते भ्रातर इमे प्रजानां पदयो नव अयजन् व्यक्तमव्यक्तं पुरुषं सुसमाहिता ततश्च मनव काले ईजिरे ऋषयो पितरो विबुधा दैत्या मनुष्या क्रतुभिर्विभुं नारायणे भगवति तदिदं विश्वमाहिदं गृहीतमायोजगुणसर्गात् अवगुणस्वद सृजामि तन्नियुक्तोऽहं हरो हरदि तद्वश विश्वं पुरुषरूपेण ताद यते अनुपृच्छसि नान्यगवद किञ्चित् भाव्यं सदसदात्मकम् न भारीमे मृषो पलक्ष्यदे न वै मनसो मृषागदि न मे हृषिकाणि पदन् पदन्द्यसत्पदे यन्मे हृदौ खण्ड्यवधा धृतो हरि सौखं सम सौखं समाम्नाय मयस्तपोमय प्रजापदीनाम् अभिवन्दितः पदि योगं निपुणं नाध्यगच्छं यद् आत्मसम्भव नतोऽस्म्यहं तच्छरणं समीयुषां भवत्ययनं सुमङ्गलम् यो आत्ममाया विभवं स्म पर्यगात् यथा नभः स्वान्दमथा परे कुदा नाखं न यूयं गतिं विदुर्न वामदेव किमुदा परेसुरा तन्मायया विनिर्मिदं विनिर्मितं चात्मसमं विजक्ष्मही यस्यावतारकर्माणि गायन्ति ह्यस्मदादय नयं विदन्ति तत्त्वेन तस्मै भगवते नमः स एष आद्य पुरुष कल्पे कल्पे सृजत्यज आत्मात्मज्ञात्मनात्मानम् आत्मान च्छ विशुद्धं केवलं ज्ञानं प्रत्यक् सम्यगवस्थितं सत्यं पूर्णमनाद्यन्तं निर्गुणं नित्यमद्वयम् ऋषे विदन्ति मुनयः प्रशान्तात्मेन्द्रियाशया यदा तदेव सत्तर्कै स्त्री स्थिरोधिप्लुतम् आध्योऽवतार पुरुष परस्य कालस्वभावमनश्च द्रव्यं विकारो गुण इन्द्रियाणि विराट् स्वरास्थाष्णुभूम्ना अहं भवो यज्ञ इमे प्रदेशा दक्षादयो ये भवदादयश्च स्वर्लोकपाला खगलोकपाला नृलोकपाला स्थललोकपाला गन्धर्वविद्याधरचारणेशा ये यक्षरक्षोरगनागनाथा एवा ऋषीणां ऋषभा पितॄणां दैत्येन्द्रसिद्धेश्वर धानवेन्द्रा अन्ये च ये प्रेदपिशाजभूत कूष्माण्ड पक्ष्यधीशा यत्किञ्जलोके भगवन्महस्वज सहत्स बलवत् श्री विभूत्यात्मवदद्भुधार्णम् प्राधान्यो या नृश आमनन्ति लीलावतारान् पुरुषस्य भूम्ना आपीयतां कर्णकषाय शोषान् अनुक्रमिष्येद इमान् सुन् श्रीहरये नमः श्रीमद्भागवते महापुराणे पारमहंस्यां संचिदायां द्वितीयस्कन्धे षष्ठोऽध्याय शस्थ... सर्वत्र गोविन्दनामसङ्गीर्तनं गोविन्द गोविन्द हरि ओम्